शीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदम् विश्वतः परमानित्यं विश्वं नारायणं हरिं विश्वम् एवेदं पुरुषः तद्विश्वम् उपजीवति पतिं विश्वस्य आत्मेश्वरं शाश्वतं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायण परो ज्योति आत्मा नारायण पर नारायण परं ब्रह्मा तत्त्वं नारायण परः नारायण परो ज्ञाता ज्ञानं नारायण परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तम् अव्ययं कविं समुद्रेऽन्तन् विश्वशम्भुवं पद्मकोश प्रतीकाशं हृदयं चापि अधोमुखम् अधोनिष्ट्यावितस्यान्ते नाभ्याम् उपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततं शिलाभिस्तु लम्बत्याकोशसन्निभं तस्यान्ते सुषिरं सूक्ष्मं तस्मिन्